ते रामानुजाय नमः। ओं नमो भगवते वासुदेवाय। जन्माद्यस्य यतोऽन्वयादितरतश्चार्थेष्वभिज्ञस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः। तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। धर्मप्रोजितकैतवोऽत्र परमो निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनं। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यते कृतिभिः शुश्रूषुभिस्सक्षणात्। निगमकल्पतरोर्गलितं फलं शुकं गात् अमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः। नैमिषे निमिषक्षेत्रे ऋषयक्षौनकादेः सत्रं स्वर्गाय लोकाय सहस्रम् असममासत। त एकदा तु मुनिः प्रातर्हुतहुताग्नयः सत्कृतं सूतमासीनं पप्रच्छुरिदमादरात्। त्वया खलु पुराणानि सेतिहासानि चानघ आख्यातानप्यधीतानि धर्मशास्त्राणि यान्युत। यानि वेदविदां श्रेष्ठो भगवान् बादरायणः अन्ये च मुनयः सूत परावरविदो विदुः। वेत्तत्वं सौम्य तत्सर्वं तत्त्वतस्तदनुग्रहात् ब्रूयुस्सिग्धस्य शिष्यस्य गुरुवो गुह्यमप्युत। तत्र तत्राञ्जसायुष्मन् भवता यद्विनिश्चितं पुंसाम् एकान्ततः श्रेयस्तन्न शंसितुमर्हसि। प्रायेणाल्पायुषः सभ्य कलावस्मिन् युगे जुनाः मन्दाः सुमन्दमतयो मन्दभाग्या ह्युपद्रुताः। भूरीनि भूरि कर्माणि श्रोतव्यानि विभागशः अतः साधुत यत्सारं समुद्धृत्य मनीषया। ब्रूहि भद्राय भूतानां येनात्मा सुप्रसीदति। सूतजानासि भद्रन्ते भगवान् सातुनां पतिः देवक्यां वसुदेवस्य जातो यस्य चिकीर्षया। तन्न शुश्रूषमाणानामर्हस्य अङ्गानुवर्णितुं यस्यावतारो भूतानां क्षेमाय च भवाय च। आपन्नसंसृतिं घोरां यन्नाम विवशो गृह्णन् ततः सद्यो विमुच्येत यद्बिभेति स्वयं भयं। यत्पादसंश्रया सूतमुनयः प्रशमायनाः सद्य पुनत्युपस्पृष्टा स्वर्धुन्यापोऽनुसेवया। को वा भगवतस्तस्य पुण्यश्लोकेड्यकर्मणः शुद्धिकामो न शृणुयाद्यश कलिमलापहं। तस्य कर्माण्युदाराणि परिगीतानि सूरिभिः ब्रूहि न श्रद्धानानां लीलया दत्तकलाः। अथाख्याहरेर्धीमन् अवतारकथाशुभाः लीलाविदतस्वैरमीश्वरस्यात्ममायया। वयं तु न वितृप्याम उत्तमश्लोकविक्रमे यच्छृण्वतां रसज्ञानां स्वादु स्वादु पदे पदे। कृतवान् किल कर्माणि सह रामेण केशवः अतिमर्त्यानि भगवान् गूढकपटमानुषः। कलिमागतमाज्ञाय क्षेत्रेऽस्मिन् वैष्णवे वयम् आसीनादीर्घसत्रेण कथायां सक्षणा हरेः। त्वन्न सन्दर्शितो धात्रा दुस्तरं निस्तीर्षतां कलिं सत्त्वहरं पुंसां कर्णधारनिवार्णवं। ब्रूहि योगेश्वरे कृष्णे ब्रह्मण्ये धर्मवर्मणि स्वां काशामदनोपेते धर्मकर्म शरणं गतः। ब्रूहि योगेश्वरे कृष्णे ब्रह्मण्ये धर्मवर्मणि स्वां काशामदनोपेते धर्मकं शरणं गतः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे प्रथमोऽध्यायः।